यत्ते अच्युस्तेन तं प्रत्यर्चयो अस्मान् वेष्टियं वयं विष्मः स्वाहा वायो यत्ते शोचिस्तेन तं प्रतिशोचयो अस्मान् वेष्टियं वयं विष्मः स्वाहा वायो यत्ते तेजस्तेन तमतेजसं कुर्यो अस्मान् वेष्टियं वयं विष्मः स्वाहा सूर्ययत्ते तपस्तेन तं प्रतितपयो अस्मान् वेष्टियं वयं विष्मः स्वाहा सूर्ययत्ते हरस्तेन तं प्रतिहरयो अस्मान् वेष्टियं वयं विष्मः स्वाहा सूर्ययत्ते अच्युस्तेन तं प्रत्यर्चयो अस्मान् वेष्टियं वयं विष्मः स्वाहा